अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रियः कान्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखमतो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थ वेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये तृतीये पादे उभयलिङ्गाधिकरणे उभयलिङ्गपादे तृतीयम् एकादशम् अधिकरणं साम्परायाधिकरणम्। साम्पराये तर्तव्याभावात् तथा ह्यन्ये छन्दत उभयाविरोधात् गतेरर्थवत्वम् उभयथान्यथा हि विरोधः उपपन्नस्तल्लक्षणार्थोपलब्धेर्लोकवत् यावदधिकारम् अवस्थितिः आधिकारिकाणाम् इति पंचसूत्रात्मकम् इदं साम्परायाधिकरणम्। अत्र उपासनं यद्यपि साधकस्य कृते निष्पन्नं भवति, सः यदा च ध्यानासक्तः भवति भगवदनुसन्धानं करोति तदानीं तदनुसन्धातुमपि अर्हति। निरन्तरं च सार्वकालिकरूपेण अनुसन्धानार्हतामपि अवाप्नोति। एकरीत्या तु भगवद्दर्शने सिद्धपुरुषः। ध्यानम् इति भवति चेत् झटिति परमपुरुषस्यैव अनुसन्धानम्। उपासकः परमपुरुषे एव शरणागतः, तं विना अन्यत् किमपि न चिन्तयति। अतः एकरीत्या तु साक्षात्कारः एव अभवत् जीवस्य कृते। अतः सः जीवः विद्वान्, परमपुरुषविषयक सद्विद्यावान् इत्यर्थः। सच्छब्दवाच्यस्य परमपुरुषस्य परब्रह्मतत्त्वस्य अनुसन्धानार्हतां योऽयम् अवाप्तः तत्तादृशः अयम्। अतः उपासनम् एतस्य कृते सम्पूर्णरूपेण निष्पन्नम् इत्यर्थः। अतः निष्पन्नोपासनः अयं विद्वान्। योऽयं निष्पन्नोपासनः परिपक्वः उपासकः साधकः परमपुरुषस्य अनुसन्धाता, तत्तादृशस्य कृते पापानां हानिः कदा भवति? यदा दर्शनम् अभूत् तर्हि पापहानिरेव अभूत् खलु। एते सुहृदः साधुकृत्यां दुष्कृतः पापकृत्याम् इत्यपि पूर्वमेव प्रोक्तम्। दर्शनम् अभूत् चेत् निष्पन्न उपासनः चेत् तदीयं सर्वं निर्गच्छति।
पापहानिरेव वा इति चेत् पापहानिः पूर्णरूपेण निष्पन्नोपाधिः, निष्पन्नसमाधिः, निष्पन्न उपासनः यो विद्वान् वर्तते तत्कृतेपि देहावसानकाले एव यावत्पर्यन्तं देहसम्बन्धः भवति तावत्पर्यन्तं पूर्णरूपेण पुण्यपापयोः हानिः न भवति। यावद् देहधारणं पुण्यपापादिकम् अपेक्षितं भवति तत्सर्वं एतस्मिन् तद्देहेन अवश्यं यत् अनुभोक्तव्यं वर्तते प्रारब्धादिकं तदनुभोक्तुम् अपेक्षितत्वेन रूपेण तत्सर्वम् एतस्मिन् शरीरे भवत्येव। यदा च देहस्य अवसानः भवति तदानीमेव पूर्णरूपेण पुण्यपापयोः हानिः। अतः देहात् उत्क्रमणकाले एव पुण्यपापयोः हानिः। देहात् उत्क्रमणकाले एव एतस्य पुण्यपापयोः अवशिष्टस्य शिष्टस्य सर्वस्यापि दायरूपेण अन्ये स्वीकुर्वन्ति तावत्पर्यन्तम् एतस्मिन्नेव भवति। अतः देहाद् उत्क्रमणकाले एव पुण्यपापयोः हानिः नाशः इति अस्मिन् साम्प्रदायाधिकरणे विचिन्त्य सिद्धान्तीक्रियते। तत् कथमिति आलोकयामः। तत्रादौ अस्य अधिकरणस्य पारायणम्। किमिदं साम्पराये कर्तव्याभावात् तथा ह्यन्ये किमिदं सुकृतदुष्कृतयोर्हानिचिन्तनं देहवियोगकाले एकदेशः क्षीयते अध्वनिशिष्टम् इति उभयत्र कर्तव्यम् उत देहवियोगकाले एव सर्वं क्षीयते इति संशयः। उभयत्र श्रुतेः देवयानेन यथा गमनान्यथानुपपत्त्या च उभयत्र हि पूर्वपक्षः इति पूर्वः पक्षः। अश्वैव रोमाणि विधूय पापञ्चन्द्रैव राहोर्मुखात् प्रमुच्य धूत्वा शरीरमकृतम् इति देहवियोगकाले स आगच्छति विरजान् नदीं तत्सुकृतदुष्कृते धूनुते इति हि अध्वन्यपि हानिश्रुतेः। देहवियोगकाले सर्वकर्मक्षये हि देवयानेन गमनसाधनं कर्म न सम्भवति। राद्धान्तस्तु तस्य तावदेव चिरं यावन्न विमोक्ष्येऽथ सम्पत्स्ये इति देहवियोगादूर्ध्वं ब्रह्मप्राप्तिव्यतिरेकेण अनुभाव्य पुण्यपापफलाभावात् अश्वैव रोमाणि विधूय पापम् इत्यादिना ऐकार्थ्यात् अध्वनि आम्नातमपि तत्सुकृतदुष्कृते धूनुते इति वाक्यं देहवियोगकाले सङ्गमयितव्यमिति। देहवियोगकाले एव हानिचिन्तनं कर्मक्षयेऽपि हि विद्यासामर्थ्यादेव देवयानेन पथागमनं न उपपद्यते। विद्या हि स्वयं सूक्ष्मशरीरस्य अनारम्भिकापि प्रकृतसुखदुःखोपभोगसाधनस्थूलशरीरस्य सर्वकर्मणां च निरवशेषक्षयेऽपि स्वफलभूतब्रह्मप्राप्तिप्रतिपादनाय देवयानेन पथा एनं गमयितुं सूक्ष्मशरीरं स्थापयति। सूत्रार्थस्तु साम्पराये देहवियोगकाले एव चिन्तनीयं। कुतः? कर्तव्याभावात् देहवियोगादूर्ध्वं ब्रह्मप्राप्तिव्यतिरेकेण तरितव्यभोगाभावात्। तथा हि अन्ये अधीयते तस्य तावदेव चिरं यावन्न विमोक्ष्येत सम्पत्स्ये इति अशरीरं वापसन्तन्न प्रिया प्रिये स्पृशतः इति च छन्दत उभयाविरोधात्। एवम् अर्थस्वाभाव्यात् देहवियोगकाले एव निरवशेषकर्मक्षये अवधृते सति तत्सुकृतदुष्कृते धूनुते इति वाक्यखण्डः
उभयाविरोधात् उभयश्रुत्यविरोधात् छन्दतो नेयः अश्वैव रोमाणि विधूय पापं धूत्वा शरीरम् अकृतम् इति तावदेव चिरम् इति उभयश्रुत्यविरोधाच्च चरमश्रुतेऽपि तत्सुकृतदुष्कृते धूनुते इति वाक्यखण्डः एतं देवयानं पन्थानमापद्यते इति प्रथमश्रुतखण्डात् प्राक् अनुगमयितव्य इत्यर्थः। अत्र चोदयति गतेरर्थवत्वमुभयथान्यथा हि विरोधः देवयानेन गतिश्रुतेः अर्थवत्वं देहवियोगकाले अध्वनि च इति उभयथा कर्मक्षये सत्येव अन्यथा देहवियोगकाले सर्वकर्मक्षये सति सूक्ष्मशरीरस्यापि आरम्भकनाशेन स्थित्यनुपपत्तेः देवयानगतिश्रुतिः विरुध्यते परिहरति उपपन्नस्तल्लक्षणार्थोपलब्धेर्लोकवत् भगवन्तमुपासीनानां देहवियोगकाले कर्म सर्वकर्मक्षयेऽपि उपपन्नो देवयानः पन्थाः कुतः तल्लक्षणार्थोपलब्धेः तल्लक्षणार्थः तज्जातीयार्थः अकर्मलभ्यार्थोपलब्धेः इत्यर्थः उपलभ्यते हि अकर्मलभ्यार्थः ब्रह्मोपासानि ब्रह्मोपासीनानाञ्च सस्वराट् भवति तस्य सर्वेषु लोकेषु कामचारो भवति इत्यादिषु लोकवत् यथा लोके राजानम् उपासीनानां प्राकृतपुरुष असाधारणातिरमणीयानेकार्थसिद्धिः तद्वत् सर्वज्ञं सत्यसङ्कल्पं महोदारं परं ब्रह्म उपासीनानां सर्वम् उपपन्नमित्यर्थः। परं ब्रह्मोपासीनानां देहपातसमये सर्वकर्मक्षयात् देहपातादूर्ध्वं कर्मफलानुभवो न विद्यते इत्येतन्न सम्भवति। वसिष्ठादीनां ज्ञानिनामपि कर्मफलरूपदेहान्तरसंयोगः पुत्रजन्मविपत्त्यादिषु सुखदुःखानुभवोऽपि दृश्यते इत्याशङ्क्याः। यावदधिकारमवस्थितिराधिकारिकाणां येषां ज्ञानिनां देहपातानन्तरम् अर्चिरादिका गतिः प्राप्ता तेषां देहपातादूर्ध्वं तरितव्यकर्म फलभोग अभावात् देहपातसमये एव कर्मक्षयः उक्तः। वसिष्ठादीनां तु आधिकारिकाणां यावदधिकारसमाप्ति न अर्चिरादिका गतिरस्ति अपि तु अधिकारे अवस्थितिरेव। अधिकारहेतुभूतकर्मणः फलदानाय आरब्धत्वात् ज्ञानिनोऽपि आरब्धं हि कर्म फलानुभवेनैव क्षीयते इति साम्परायाधिकरणम्। सुकृतदुष्कृते धूनुते सुकृतं दुष्कृतम् उभयमपि विनष्टं भवति। तदपि अश्वैव रोमाणि विधूय इत्युक्तत्वात् यथा अश्वः स्वकीय रोमाणि विधवनपुरस्सरं सम्पूर्णरूपेण पातयति तथा एते पुण्यपापादिकं निखिलमपि सम्पूर्णरूपेण परित्यज्य विधवनं कृत्वा परित्यज्य निर्गच्छन्ति। एकमपि पुण्यं पापं वा स्वस्मिन् न स्थापयन्ति। एवमेते कृतसाक्षात्काराः उपासकाः ब्रह्मज्ञानिनः सर्वं परित्यज्य गच्छन्ति। परित्यजन्ति इति चेत् तदानीं तत् कुत्र गच्छति इति चेत्
पुण्यं पुण्यशालिनः स्वीकुर्वन्ति, पापं पापिनः स्वीकुर्वन्ति। मित्राणि पुण्यम् एवञ्च अरयः शत्रवः पापं स्वीकुर्वन्ति, नाम तान् प्राप्नुवन्ति, ते स्वीकर्तुम् इच्छन्ति उत न। अरयः शत्रवः, एतस्य शत्रवः ये केचन वर्तन्ते, तेषु ये तेषां पापादिकं निर्गच्छन्ति, प्रविशन्ति, प्रविष्टं भवन्ति। एवञ्च पुण्यं मिथ्याकारकं तु ये परं मित्राणि वर्तन्ते तेषु गच्छन्ति इति स्पष्टरूपेण च उपपादितम्। तत्पूर्वतन अधिकरणेपि अस्माभिः अधिकृतम्। समीचीनं हानिचिन्तनं तु अस्त्येव। एषः क्षयः देहवियोगकाले भवति उत मध्येपि कदाचित् गमनकालेपि भवति। यतोहि गमनकालेपि तत्तादृशक्रमः भवति इत्येवं रूपेण एकत्र श्रुतौ श्रूयमाणः वर्तते। स आगच्छति विरजां नदीं तत्सुकृतदुष्कृत इति वदति। विरजां नदीम् आगच्छति, तदानीं सुकृतदुष्कृते धूनुते इति तत्र उक्तम्। तर्हि विरजानदीपर्यन्तमपि एतस्य तु गमनमस्त्येव खलु। लोकाद् लोकान्तरं गच्छति एषः अर्चिरादिमार्गेण। लोकाद् लोकान्तरं गच्छति चेत् तदानीं विरजापर्यन्तं गमनमपेक्षितम्। अतः तावत्पर्यन्तं यावत् गमनादिकं वर्तते तावत्पर्यन्तं तु पुण्यपापादिकम् अपेक्षितमेव, कर्म अपेक्षितमेव। अतः तद्भवत्येव, तत्पूर्णरूपेण तु विरजायामेव गच्छति, निर्गतं भवति इति ज्ञायते। अतः एकत्र वाक्यात् यदा एषः इतः निर्गच्छति तदानीं परित्यज्य गच्छति इति ज्ञायते। एकत्र तु स आगच्छति विरजां तत्र इत्येवं रूपेण श्रूयते। अतः एतस्य पुण्यपापयोः क्षयः किं देहवियोगकाले भवति उत मध्ये मार्गेऽपि तत्र भूत्वा अन्ततो गत्वा विरजायां पूर्णं भवति इति सन्देहस्य अवकाशः भवति। अतः तत्सन्देहमत्र संशयमत्र उद्घाट्य तत्र पूर्वपक्षसिद्धान्तरूपेण आशयं प्रकाश्य निर्णयः अत्र दीयते। इदं सुकृतदुष्कृतयोः हानिचिन्तनं देहवियोगकाले, देहवियोगः भवति तदानीम् एकदेशः क्षीयते, एकांशः। नाम यावत् गमनार्थम् अपेक्षितं तावत् सर्वं क्षीणं भवति। गमनं तु अपेक्षितं खलु। अतः गमनं यद्वर्तते तदर्थं यावत् पुण्यपापादिकम् अपेक्षितं तत् सहैव भवति। तत्तु अन्ततो गत्वा स आगच्छति विरजां तीर्त्वा इत्युक्तत्वात् तत्र विरजायां सर्वं गच्छति। देहवियोगकाले एकदेशः क्षीयते। अध्वनिशिष्टम् इति उभयत्र, अध्वनि मार्गे अन्यत् सर्वमपि शिष्टम् अवशिष्टं सर्वमपि नष्टं भवति इति उभयत्र देहवियोगकाले अध्वनि च इति उभयत्र क्षयः। अथवा देहवियोगकाले एव सर्वकर्मक्षयः इति संशयः। यतोहि एतस्य देहवियोग सर्वकर्मक्षयः न भवति तर्हि गमनमेव न भवति खलु। पुण्यपापादिकं सर्वमपि प्रणष्टं भवति चेदेव एषः ब्रह्मविद्याधिकारी परमपुरुषलोकगमनार्थमेव अधिकारी भवति, अन्यथा मोक्षाधिकारी एव न खलु। अतः देहवियोगकाले एव सर्वकर्मक्षयः भवेदेव। तदानीमेव अर्चिरादिमार्गेण प्रवेशः, अन्यथा धूम्रादिमार्गेण स्यात्। अतः अर्चिरादिमार्गेण प्रवेशार्थमेव अपेक्षितम्। अतः देहवियोगकाले एव सर्वकर्मक्षयः इति तु वक्तव्यं वस्तुतः।
परन्तु तावत्पर्यन्तं गमनमस्ति खलु, अतः तदर्थमपेक्षितम्, अतः मध्येपि गच्छति, मध्येपि, अतः उभयत्र कर्मक्षयः इति पूर्वपक्षिणाम् आशयः। देहवियोगकाले एव सर्वकर्मक्षयः इति सिद्धान्तिनाम् अभिप्रीतिः। पूर्वपक्षिणाम् अभिप्रायस्य भावः एषः वर्तते यत् उभयत्र श्रुतिरस्ति, अतः देहवियोगकाले एवञ्च विरजायां स आगच्छति विरजां तत्सुकृततुष्कृते धूनुते इति। उभयत्र श्रुतेः देवयानेन यथा गमन अन्यथा अनुपपत्या च उभयत्र देवयानमार्गेण गमनमपेक्षितं खलु, गमनं तु पुण्य कर्म विना न भवति। अहं गच्छामि इति चेत् मयि किमपि कर्म अस्ति, तत् कर्म क्षयार्थमेव अहं गन्तुम् अर्हामि, अन्यथा गमनमेव न भवति। पुण्यमस्ति चेत् तदानीं पुण्यक्षेत्रादिषु गमनं भवति, पापमस्ति चेत् तदानीं पापक्षेत्रादिषु पापस्थानेषु गमनादिकं भवति। तदाधारेणैव अस्माकमपि निर्णयः पुण्येन गमनम् उत पापेन इति। अहं ग्रामात् ग्रामान्तरं गच्छामि चेत् मदीयकर्माधारेणैव अहं ग्रामात् ग्रामान्तरं गच्छामि, गमनेनैव गमन आधारेणैव कर्मणा पापेन अहं गच्छामि उत पुण्येन गच्छामि इति तु निर्णेतुं शक्यते। वदामः अपि वयं कदाचित्, किं कर्तुं शक्नोमि, मदीयं पूर्वकृतं किमपि पापं तदाधारेण अहं तावद्दूरम् एतादृशक्षेत्रे एतादृशस्थानं प्रति गच्छामि इति। ये केचन वदन्ति न, मदीयं पूर्वजन्मकृतं सुकृतं तत्फलेनैव अहम् इदानीम् एतावद्दूरम् एतत् क्षेत्रपर्यन्तम् एतद् दिव्यदेशपर्यन्तम् अहं गच्छन् वर्ते इत्येवं रूपेणापि वयं चिन्तयामः। अतः पुण्यपापरूपकर्माधारितमेव लोकेऽपि गमनादिकं वयम् आलोकयामः। इदानीं तु सुकृतलोकपर्यन्तं गमनं, तत्रापि वैकुण्ठं प्रति परमपुरुषलोकं प्रति। एषः ब्रह्मवेत्ता तल्लोकं गच्छति इति चेत् तद्गमनं भवेत्, गमनं तु एतन्मार्गेण भवति, तत्र लोकादिषु गच्छति, अन्ततो गत्वा विरजायां तरणं करोति, तावत्पर्यन्तं तु गमनं पुण्याधारेणैव भवति। अतः तत् पुण्यदाख्यम् एकं कर्म तु तत्र भवत्येव, तदपि कर्म विरजायां पूर्णरूपेण निरस्तं भवति, अनन्तरमेव ब्रह्मलोकाधिकारी भवति। अतः आदौ अपि भवति, मध्येपि कुत्रचित् भवेत्, अन्ततो गत्वा विरजायां पूर्णरूपेण भवति। आदौ अन्ते च इति उभयत्रापि कर्मक्षयः केवलं देहवियोगकाले एव इति न। तद्विषये श्रुतिरपि प्रमाणरूपेण दृश्यते। किं वक्ति, अश्वैव रोमाणि विधूय पापं चन्द्र इव राहोर्मुखात् प्रमुच्य। चन्द्रः यथा राहोः मुखात् प्रमुच्य गच्छति तद्वत् एषः सर्वं परित्यज्य गच्छति इति धूत्वा शरीरमकृतं कृतात्मा एषः शरीरं सर्वं पूर्णरूपेण अत्र धूत्वा धवनं कृत्वा सम्पूर्णरूपेण विधवनं कृत्वा निर्गच्छति इति देहवियोगकाले तु भवति इति उक्तम्। अनन्तरं स आगच्छति विरजां नदीं, विरजां नदीम् आगच्छति इति तावत्पर्यन्तं वक्ति। तत्र तत्सुकृतदुष्कृते धूनुते इति हि अध्वन्यपि अहानिश्रुतिः। इति देहवियोगकाले सर्वकर्मक्षये हि देवयानेन गमनसाधनं कर्म न सम्भवति। अतः यदि देहवियोगकाले सर्वकर्मक्षयः इत्येवं रूपेण भवति, तदानीं तु अर्चिरादिमार्गेण देवमार्गेण देवयानेन गमनम् इत्याकारकं तु न भवत्येव खलु, कर्माधारितमेव खलु गमनम्।
पुण्याधारितमेव खलु गमनम् अतः तदपेक्षितं तादृशगमनापेक्षितं तु पुण्यं तु एतस्मिन् भवेदेव तदानीमेव एषः गन्तुं पारयति तदपि अन्ततो गत्वा परित्यजति तदानीमेव सः वैकुण्ठाधिकारी भवति परमपुरुषलोकाधिकारी भवति इति तु आपाततः श्रुत्यादि अवलोकनेन ज्ञायते एव खलु इति पूर्वपक्षिणाम् आशयः। एवं सति राद्धान्तस्तु तस्य तावदेव चिरं यावन्न विमोक्ष्ये अथ सम्पत्स्ये साम्पराये साम्परायः इति चेत् देहवियोगकालः सम्यक् प्रतिपत्तिकालः साम्परायः वियोगकालः साम्पराये एव देहवियोगकाले एव किं चिन्तनीयं सर्वकर्मक्षयादिकं चिन्तनीयं सर्वकर्मक्षयः तदानीमेव शिष्टं भवति विरजायां सर्वं गच्छति इत्येवं रूपेण न गमन अर्हता एव सर्वकर्मक्षयेण भवति अन्यथा गमनमेव न भवति गमनापेक्षितं कर्म इति तु न भवत्येव एतादृश परमपुरुषलोकगमनार्थम् अर्चिरादिमार्गेण गन्तुम् एतस्मिन् एकमपि लघुतरमपि कर्म न भवेदेव सर्वकर्मक्षये एव गमनम् अतः सर्वकर्मक्षयः एव गमनस्य कृते अधिकारः सः अन्यथा अर्चिरादिमार्गेणैव गमनं न भवति स्पष्टयन्ति श्रुतिवाक्याधारेणैव स्पष्टयन्ति तस्य तावदेव चिरं यावन्न विमोक्ष्ये यावत् एतस्मात् देहात् विमोकः न भवति तावदेव तत्पुण्यपापादिकम् एतस्मिन् भवति यदा च एषः एतस्मात् देहाद् विमुक्तः तदानीम् एतत् पुण्यपापादिकं सर्वमपि नष्टं भवति यतोहि एषः ब्रह्मविद्याधिकारी सम्पन्नः परमपुरुषद्रष्टा उपासकः निष्पन्न उपासनः साधकरूपेण विद्यमानः नास्ति एषः उपासनं निष्पन्नतरम् इत्यपि वक्तुं शक्यते अत एव एषः देवयानपथि गन्तुम् अधिकारी अपि भवति कर्म वर्तते चेत् पुण्यपापरूपं किमपि गन्तुमेव न पारयति तदेव वक्ति अथ यावत् तस्य तावदेव चिरं यावन्न विमोक्ष्ये यावद् विमोकः न भवति तावदेव तत्कर्म तस्मिन् भवति अनन्तरम् एषः एतस्मात् निर्गत्य सम्पत्स्य सम्प्राप्तिः भवत्येव सम्यक् प्रतिपत्तिः परमपुरुष अवाप्तिः लोकावाप्तिः दर्शनं साक्षात्कारः तस्मिन् लोके नित्यवासः नित्यकैङ्कर्यं सर्वं तत्कृते भवत्येव अतः देहवियोग अनन्तरं किमपि अनुभाव्यं पुण्यपापादिकं सर्वथा न भवत्येव ब्रह्मप्राप्तिं विना अन्यत् किमपि न भवति अनुभाव्यं पुण्यपापादिकम् अतः पुण्यपापस्य फलमेव किमपि अनुभोक्तव्यं नास्त्येव वर्तते केवलमेव ब्रह्मप्राप्तिः अतः ब्रह्म व्यतिरिक्तं किमपि पुण्यपापफलादिकम् अनुभोक्तव्यं तदानीं न भवत्येव अतः पुण्यपापादिकं किमपि एतस्मिन् संघुष्टम् अन्वितं न भवत्येव अत एव श्रुतौ अपि स्पष्टं प्रोक्तम् अश्व इव रोमाणि विधूय पापं पुण्यं पापम् इति चेत् तत् पुण्यस्यापि उपलक्षणम् अश्व इव रोमाणि विधूय
दृष्टान्तोऽपि दत्तः राहो चन्द्रः राहोः चन्द्रः अस्ति खलु मुखात् यथा प्रमुक्तो भवति राहोः ग्रहणात् मुक्तः चेत् स्वच्छः एषः चन्द्रः पूर्णिमा चन्द्रः पूर्णरूपेण प्रकाशमानः भवति एवं एषः पूर्णचन्द्रो दयालुः इत्याद्युक्तरीत्या एतादृशः एषः पूर्णरूपेण प्रकाशमानः भवति एतस्मिन् कदापि कर्मसम्बन्धः कथमपि भवितुमेव नार्हति यतोहि अनुभाव्यम् अन्यत् किमपि पुण्यपापफलं नास्त्येव खलु वाक्यद्वयं तस्य तावदेव चिरं यावन्न विमोक्ष्येत सम्पत्स्ये इत्याकारकं वाक्यम् अश्वैव रोमाणि विधूय पापं चन्द्रः राहोर्मुखात् धूत्वा शरीरमकृतं कृतात्मा तावत्पर्यन्तं वदति ब्रह्मलोकमभिसम्भवानि इति तावत्पर्यन्तं वाक्यम् इति अनयोः द्वयोः वाक्ययोः समानार्थकत्वम् अस्माभिः अवधारणीयम् तदवगन्तव्यम् अतः ऐकार्थ्यम् आकलय्य एतत् उपपादितं तर्हि अन्यदेकं वाक्यं अस्ति खलु सा आगच्छति विरजां नदीं तत्सुकृतदुष्कृते धूनुते इत्यस्ति खलु इति चेत् स आगच्छति विरजां नदीं नाम विरजां नदीम् आगन्तुं एषः अर्हो भवति तदानीं पुण्यपापादिकं विमुक्तं भवति इति चेत् तत्र विमुक्तं भवति इति नास्तः स आगच्छति विरजां नदीं तदर्थम् इदानीं देहवियोगकाले पुण्यपापयोः विमोको भवति पुण्यपापयोः विमोको भवति चेदेव खलु सः गन्तुमर्हति नदीं प्रति तत्रापि विरजां नदीं प्रति पूर्वयोग्यतां विना तु गमनमेव न भवति पूर्वयोग्यताभावे उत्तरगमनं कथं स्यात् अतः तत्र वाक्यद्वयेन ऐकार्थ्यं यत् दृढीकृतं वर्तते तदानुगुण्येनैव एतस्य वाक्यस्यापि अर्थावधारणादिकम् अस्माभिः कर्तव्यं तद्विरुद्धरूपेण कथमपि कर्तुं न शक्यते अतः तदपि देहवियोगकाले एव इति सङ्गमयितव्यम् कदा सुकृतदुष्कृते धूनुते देहवियोगकाले सुकृतदुष्कृते धूनुते तदानीं एषः आगच्छति विरजां नदीं सुकृतदुष्कृतधवन अनन्तरमेव विरजां नदीम् आगच्छति सः इति तदानुगुण्येनैव इदं वाक्यमपि अस्माभिः अन्वेतव्यं सः आगच्छति सति तदानीमेव एतत् सुकृतदुष्कृते धूनुते इत्येवं रूपेण सतिसप्तमी प्रयोगाधारेण अर्थानुसन्धानादिकं न कर्तव्यं सुकृतदुष्कृते धूनुते तदानीमेव एषः विरजां नदीम् आगच्छति इति देहवियोगकाले एव सुकृतदुष्कृतयोः विनाशः इति एतस्य वाक्यस्यापि अर्थं सङ्गमयितव्यम् अतः देहवियोगकाले एव हानिचिन्तनं नाशचिन्तनं पुण्यपापयोः विनाशचिन्तनं न तु पुण्यपापयोः विनाशः मध्येपि कदाचित् तत्र विरजा स्नान समयेऽपि भवति इति अनुसन्धेयम् इत्यर्थः विद्या हि स्वयं सूक्ष्मशरीरस्य अनारम्भिकापि प्रकृतसुखदुःखोपभोगसाधनस्थूलशरीरस्य सर्वकर्मणां च निरवशेषक्षयेऽपि स्वफलभूतब्रह्मप्राप्तिप्रतिपादनाय देवयानेन पथा येनं गमयितुं सूक्ष्मशरीरं स्थापयति पश्यन्तु एषः देहवियोगकाले सुकृतदुष्कृतयोः हानिं प्राप्नोति संपूर्णरूपेण नष्टः
तदानीं एषः आत्मा देवयानेन गच्छति। गमनार्थं तत्र किमपि प्रारब्धकर्मादिकम् अथवा कर्मादिकं पुण्यपापादिकम् अपेक्षितं न भवति। गमनार्थं शरीरम् अपेक्षितं भवति। तद्धि शरीरम् एतत् स्थूलं न भवितुमर्हति, यतोहि तत् परित्यक्तम्। अपि तु एषः कथं गच्छति इति चेत् सूक्ष्मशरीरेण गच्छति। सूक्ष्मशरीरस्य कृते किमपि तत्र आरम्भकमेव नास्ति। एषः विद्यया अधिकृत अधिकारी, अतः सूक्ष्मशरीरं यत् वर्तते तेनैव गच्छति। तत् सूक्ष्मशरीरं न हि कदापि भोगस्य कृते साधनं। भोगसाधनं तु स्थूलशरीरम्, एतत्तु सूक्ष्मशरीरं। सूक्ष्मशरीरं यद्वर्तते तत् सुखदुःख उपभोगसाधनं नास्ति। यत् प्रकृतिसम्बन्धेन विद्यमानमासीत् पूर्वं पाञ्चभौतिकं देहम् इत्येवं रूपेण उच्यमानं, तत् पुण्यपापयोः भोगसाधनभूतम्। इदं तु एवं नास्ति। अतः निरवशेषेणैव तत्तादृशस्य स्थूलशरीरस्य पूर्णरूपेण स्वकर्मणा विनाशः जातः। अतः निरवशेषक्षयेपि सर्वकर्मणाञ्च सम्पूर्णरूपेण क्षयो जातः। तथापि तदीयं यत् फलं वर्तते, परमफलरूपं परमपुरुषस्य प्राप्तिरूपं फलं, तत्तादृशस्य फलस्य प्राप्त्यर्थं देवयानेन येनं परमपुरुषः गमयति, तदर्थं सूक्ष्मशरीरम् अनुगृह्णाति। तत्तादृशेनैव सूक्ष्मशरीरेण एषः परमं यत् फलं वर्तते परमपुरुषप्राप्तिरूपं तत् अवाप्नोति। अतः गमयितुमेव एनं सूक्ष्मशरीरं स्थापयति तत्र, अन्यथा सूक्ष्मशरीरस्यापि अपेक्षा नास्ति। यतोहि देवयानेन एषः अर्चिरादिमार्गेण गच्छति खलु, गमनार्थं सूक्ष्मशरीरम्। अन्यथा कर्माधारेण गच्छति इति चेत्, पुण्यपापाधारेण गच्छति इति चेत् स्थूलशरीरेणैव गच्छेत्। यतोहि कर्मणः आधार आश्रयस्थानं तत् पुण्यपापरूपफलस्य भोगस्थानं तत् शरीरमेव भवति। तत्तु प्राकृतिकं स्थूलं शरीरं, तत्तु अत्र परित्यजति। गमनं तु सूक्ष्मशरीरेण भवति। अतः गमयितुमेव तत् सूक्ष्मशरीरं स्थापयति तत्र। अतः सूक्ष्मशरीरं विहाय स्थूलशरीरस्यैव विनाशं करोति, यच्च भोगसाधनभूतमासीत्, भोग आयतनभूतमासीत्। इदं सूक्ष्मशरीरं भोगायतनं न। अतः सूक्ष्मशरीरं स्थापयति। सूत्रार्थस्तु साम्पराये पुनः सूत्रस्य आधारेण अर्थानुसन्धानं सिद्धान्तितं दृढयति। साम्पराये देहवियोगकाले किं हानिचिन्तनं, पुण्यपापयोः हानिचिन्तनं कुतः? तर्तव्याभावात्। तदग्रे किमपि तर्तव्यं नास्ति, तरितव्यम्। अन्यत् किमपि प्राप्य अनुभुज्य परिपूरणीयं किमपि नास्ति। देवयानमार्गेण गच्छति, तत्तल्लोके स्वागतादिकं प्राप्नोति, तत्र किमपि तेन अनुभोक्तव्यं नास्ति। ब्रह्मज्ञानी एषः। एते स्वागतं कुर्वन्ति चेत् न कुर्वन्ति चेत् सर्वं समानं। यतोहि ब्रह्मविद् एषः, ब्रह्मज्ञानी। यदि एते स्वागतं कुर्वन्ति तर्हि तेषां कृते लाभः। एषः कदापि निरीक्षामपि न करोति, ब्रह्मज्ञानी एषः। अतः ये परं गौरव अर्हाः भवन्ति ते गौरवस्य निरीक्षां न कुर्वन्ति।
यतोहि तत्तादृशं किमपि प्राप्तव्यं येभिः न भवत्येव, तर्तव्यं किमपि नास्ति एतेषां कृते। अतः तर्तव्य अभावात् देहवियोगकाले एव हानिचिन्तनम्। देहादूर्ध्वं देहवियोगादूर्ध्वं ब्रह्मप्राप्तिव्यतिरेकेण इति ब्रह्मप्राप्तिभिन्नत्वेन ब्रह्मप्राप्तिं विनाय विना तद्विरुद्धरूपेण किमपि भोगादिकं तत्र प्राप्तव्यं नास्त्येव। एते देवयानपथा गच्छन्ति, तत्र लोकादिकम् अग्रे अग्रे सरन्ति, तत्र किमपि येभिः प्राप्तव्यं किमपि न भवति, भोज्यमपि किमपि न भवति। अहम् एतन्मार्गेण गच्छामि, तत्र किञ्चित् भोगं कृत्वा गच्छामि इत्यादि धिया एते न गच्छन्ति। तत्र एते एतादृशधिया गच्छन्ति चेत् एते ब्रह्मज्ञानिनः एव न, साक्षात्कृतब्रह्म स्वरूपाः न भवन्ति। साक्षात्कृतब्रह्मस्वरूपाः इति चेत् तदानीं तैः तर्तव्यं, प्राप्तव्यम्, अनुभोक्तव्यम्, अनुभुज्य समापनीयं किमपि नास्ति। तथा हि अन्ये अधीयते, तथैव अन्ये शाखिनः अपि अधीयते इति दर्शयति। यावत्पर्यन्तं शरीरसम्बन्धः तावत्पर्यन्तमेव प्रियाप्रिययोः पुण्यपापफलयोः स्पर्शः। एतन्मत्कृते प्रियं भवति, एतत् अप्रियं भवति इत्यादिकं कियत्पर्यन्तं, यावत्पर्यन्तं शरीरसम्बन्धोऽस्ति तावदेव। अशरीरं वा वसन्तं प्रियाप्रियेण स्पृशतः। शरीरवियोगादूर्ध्वम् इदं प्रियम् इदम् अप्रियम् इत्येवं रूपेण किमपि न भवति, यतोहि एतेषां कृते किमपि पुण्यपापादिना अधिगन्तव्यमेव न भवति। अतः अन्यशाखिनामपि एतस्मिन् विषये स्पष्टप्रतिपत्तिरूप उपपादनं दृश्यते इति दर्शयन्ति प्रमाणरूपेण। तथा हि अन्ये शाखिनः अपि अधीयते छान्दोग्ये इत्यर्थः। अशरीरं वा वसन्तं प्रियाप्रिये न स्पृशतः, न प्रियाप्रिये स्पृशतः इत्येव वाक्यम्। इति च छन्दत उभयाविरोधात् एवं अर्थस्वाभाव्यात् देहवियोगकाले एव निरवशेषक्षये अवधृते सति देहवियोगकाले एव सम्पूर्णरूपेण कर्मक्षयः तेषां कृते ये परं एतत् निष्पन्नोपासनाः विदुषः विद्वांसः तेषां कृते निरवशेषेण किञ्चिदपि शिष्टं न भवति, तथा कर्मक्षयो भवति। देहवियोगकाले एव मध्ये कुत्रापि न, नाम तत्र विरजायाम् अवशिष्टं सर्वं गच्छति इत्येवं रूपेण न, अवशिष्टमपि सर्वम् अत्रैव। अन्यत् किमपि शिष्टम् अस्ति तर्हि प्रारब्धं किमपि अस्ति चेत् तदनुभुज्यैव, तस्य अनुभोगपर्यन्तम् अत्रैव भवन्ति, यतोहि प्रारब्धं तत् फलं दातुम् आरब्धम्, आरब्धम् अनुभोक्तव्यमेव, अवश्यम् अनुभोक्तव्यं कृतं कर्म शुभाशुभं तत्तु अनुभोक्तव्यमेव, प्रारब्धम् आरब्धं फलं दातुम् अतः अनुभवन्त्येव। यत् अनारब्धं फलं दातुं तत्सर्वमपि एतस्य उपासनस्य बलेन परमपुरुषस्य परमकरुणानुग्रहेण सर्वं नष्टं भवति। उपासनबलेन नाम साक्षात् परमपुरुषस्य निरन्तर अनुसन्धानेन
ब्रह्मज्ञानी खलु ब्रह्मज्ञानी अतः सद्विद्या बलेन सर्वं नष्टं भवति परन्तु प्रारब्धं तु अनुभोक्तव्यमेव तत् प्रारब्धमपि संकोचविकासादिकं कर्तुमर्हति परमपुरुषः स्वीय परमानुग्रहेण इति तु अग्रे वक्ष्यति परन्तु अनुभवति इति तु निश्चितं संकोचं कृत्वा वा अनुभवति परन्तु अनुभवति नाम इतोपि जन्मचतुष्टये जन्मपञ्चके च अनुभोक्तव्यं यत्किमपि वर्तते तदपि इदानीमेव अनुभुज्य परिपूरयति यतोहि फलं दातुम् आरब्धं तद् अन्यजन्मन्यपि अग्रिमेष्वपि अनुभोक्तव्यम् इदानीमेव आकृष्य अनुगृह्य सः परिपूरयति यतोहि एषः प्रपन्नः शरणागतः परमपुरुषस्य निरन्तर अनुसन्धाता उपासकः निष्पन्नोपासनः सततं परमपुरुषस्य अनुसन्धानं करोति अतः सर्वं नष्टमेव भवति इदानीमेव एतत् शरीर अवसाने एव अत एव पूर्वाचार्याः सर्वेपि अद्यावधि वारं वारम् अस्मत्कृते उपदेशं कुर्वन्ति इदं दुर्लभं मानुषं जन्म वैष्णवं जन्म शरणागतिः अस्माभिः कृता समाश्रिताः वयम् अतः एतस्मिन् जन्मनि कथमपि स च लोकः अप्राकृतलोकः परमपुरुषलोकः भगवल्लोकः मोक्षलोकः अवाप्तव्यः एव अतः तदर्थं निरन्तरम् अनुसन्धानमपेक्षितम् उपासनमित्याकारकं निष्पन्नमेव भवेत् साक्षात्कृत भगवद्धर्माणः भवेयुः अतः कथमपि इदं जन्म अस्माभिः निरर्थकं न कर्तव्यं सार्थकं कार्यं कथमपि वैष्णवाः भवन्तु समाश्रिताः भवन्तु आचार्योपसन्नाः भवन्तु परमपुरुष अनुसन्धातारः भवन्तु इति तु वारं वारं कथयन्ति एतद्देहावसाने तु मोक्ष एव यत्किमपि अन्यद्वर्तते तत्सर्वम् इदानीमेव नष्टं भवति अवशिष्टं किमपि अस्ति चेत् इदानीमेव भुक्त्वा परिपूरयति अन्ततो गत्वा शरीर अवसानकाले शुद्धो भूत्वा सम्पूर्णं सर्वं परित्यज्य निर्गच्छति अश्वैव रोमाणि विधूय अतः देहावसानकाले एव सर्वबन्धविमोकः तदग्रे नास्ति सुकृत दुष्कृते धूनुते इति वाक्यखण्डः उभयाविरोधात् उभयश्रुत्यविरोधात् सुकृत दुष्कृते धूनुते इत्याकारकं यद्वाक्यं वर्तते तद्वाक्यखण्डः वर्तते सः उभय अविरोधात् नाम यद्वाक्यं सः आगच्छति विरजां तत्रापि विरजां नदीं तत्रापि सुकृत दुष्कृते धूनुते इत्यस्ति अत्रापि वर्तते अतः उभयत्र विद्यमानं तद्वाक्यमस्ति खलु तद्वाक्यखण्डः अस्ति खलु सः अस्माभिः उभय अविरोधेन नेयः सुकृत दुष्कृते धूनुते तदानीं विरजां नदीं सः आगच्छति सुकृत दुष्कृते धूनुते सः देवयानेन गच्छति इति उभय अविरोधेनैव तद्वाक्यखण्डस्य व्याख्यानं छन्दतः नेयः श्रुति अनुरोधेनैव अस्माभिः ग्राह्यः अश्वैव रोमाणि विधूय पापं पुण्यं यद् धूत्वा शरीरम् अकृतं कृतात्मा एवञ्च अपरमपि वाक्यम् उक्तं खलु तस्य तावदेव चिरम् इत्याकारकं वाक्यान्तरं तदपि अविरुद्धमेव वर्तते अतः तदपि विरुद्धं न भवेत् अत्र एकवारं तत्र एकवारम् इति चेत् तस्य तावदेव यावच्चिरं यावन्न विमोक्ष्य इत्यस्य कुत्र अर्थः तर्हि तद्वाक्यं विरजायामेव अन्वेति इति वक्तव्यं भवति अत्र तु नान्वेति यतोहि कर्म भवति अवशिष्टम्
अतः तदानीं तस्य तावदेव यावन् चिरं न विमोक्ष्य इति न वक्तुं शक्यते। चिरं न विमोक्ष्यति चेत् विमोकः तत्रैव विरजायामेव, अतः तत्रैव अन्वेतव्यं भवति तद्वाक्यस्य। परन्तु इदं वाक्यम् उभयवाक्ये अपि अन्वितं भवति। कदा? यदा च एतस्य वाक्यस्य अश्वैव किमस्ति, धूत्वा शरीरमकृतं कृतात्मा तद्वाक्यमस्ति खलु, सुकृतदुष्कृते धूनुते इत्याकारकस्य वाक्यस्य यथा अर्थान्वयः क्रियते तथैव भवति तत्। अतः तत् उभय अविरोधेनैव अन्वेतव्यम्। चरमश्रुते उभयश्रुत्यविरोधाच्च चरमश्रुतेऽपि तत्सुकृतदुष्कृते इति वाक्यखण्डः एतं देवयानं पन्थानमापद्यते इति प्रथमश्रुतखण्डात् प्राक् अनुगमयितव्यः। अतः प्रथमश्रुतखण्डात् प्राक् सः देवयानमागच्छति, सः विरजान् नदीं आगच्छति विरजान् नदीं यद् अनन्तरमेव तत्सुकृतदुष्कृते धूनुते इत्यस्ति। परन्तु तद्वाक्यखण्डं पूर्वं वक्तव्यं। तत्सुकृतदुष्कृते धूनुते स आगच्छति विरजान् नदीं। सुकृतदुष्कृतधवनं भवति चेत् विरजां नदीम् आगच्छति। विरजां नदीम् आगच्छति कदा? देवयानपथा आगच्छति चेत्। देवयानपथागमनं कदा भवति? सुकृतदुष्कृते धूनुते इति। सुकृतदुष्कृतविधवनं भवति चेदेव। अतः सुकृतदुष्कृतविधवनम् अनन्तरं देवयानपथागमनं ततश्च विरजाप्राप्तिः तत्तरणम् इत्येव वक्तव्यं। तत्र पुनः विधवनम् इत्येवं रूपेण उपपादनं न कर्तव्यम् इत्यर्थः। अतः प्रथमश्रुतखण्डात् प्राक् तस्य अनुगमनं कर्तव्यम्। अन्वयः कार्यः, अतः अनुगमयितव्यः। अत्र पुनः आशङ्कां करोति, चोदयति। गतेरर्थवत्वम् उभयथा अन्यथा हि विरोधः। गतिरस्ति खलु, देवयानेन पथा गमनं देवयानेन इत्येवं रूपेण वदति। गतेः अर्थवत्वं वक्तव्यं खलु, तदानीं गतिः उभयथा एव भवति खलु। देवयानेन गतिश्रुतेः अर्थवत्वं देहवियोगकाले अध्वनि च इति भवति खलु। देहयानेन गमनं तदानीं पूर्वं सुकृतदुष्कृतयोः विधवनं। गमनकाले सुकृतदुष्कृतयोः विधवनं कुत्र? विरजायां। देहवियोगकाले इति चेत् तदानीम् अश्वैव रोमाणि विधूय इत्येवं रूपेण उक्तं, तत्रापि सुकृतदुष्कृते धूनुते इति। अतः गतिः तदानीमेव खलु प्रयोजनवद्भवति, अन्यथा गतेः प्रयोजनवत्वमेव न सिद्ध्यति। अतः उभयथा कर्मक्षये सत्येव तद्भवति, अन्यथा गतिः सार्थका न भवति। अन्यथा देहवियोगकाले सर्वकर्मक्षये सति सूक्ष्मशरीरस्यापि आरम्भकनाशेन स्थित्यनुपपत्तेः देवयानगतिश्रुतिः विरुध्यते। तत्र देहवियोगकाले सर्वकर्मक्षयः भवति चेत् शरीरमेव नास्ति। इदानीं तु शरीरम् एकं वर्तते, सूक्ष्मशरीरं। तस्य सूक्ष्मशरीरस्य आरम्भकारणं तु नष्टं नास्ति। सूक्ष्मशरीरस्य यत् आरम्भकं वर्तते तत् तत्रैव नष्टं भवति विरजायां। तदारम्भकं यत् पुण्यपापादिकं वर्तते तस्य विनाशः तत्रैव। तदानीमेव एतस्य सूक्ष्मशरीरस्य गमनं सम्भवति। तदानीमेव गतिः इत्याकारिका अर्थवती भवति, प्रयोजनवती भवति।
कारणं विनैव गमनम् इत्येवं रूपेण भवति। यदि पुण्यपापरूपं किञ्चित् शिष्टं तदानीमेव एतत् सूक्ष्मम् एकं शरीरम् इत्याकारकं गन्तुं योग्यत्वेन रूपेण भवति, अन्यथा गमनमेव न भवति खलु। अहम् इतः तत्र गच्छामि चेत् मदीयकर्माधारेणैव खलु गच्छामि, स्थूलशरीरे अपि। एवञ्च सूक्ष्मं तु शरीरं वर्तते, तदारम्भकं किमपि कर्म भवेदेव, तदानीमेव एतत् शरीरं तावत्पर्यन्तं तिष्ठति, तावत्पर्यन्तं गच्छति। अतः गतेः अर्थवत्वम् उपपादनीयं चेत्, प्रयोजनवत्वं वक्तव्यं चेत्, नाम कारणेन विना किमपि कार्यं न भवति, कारणमस्ति चेदेव कार्यमित्याकारकं सिद्ध्यति, सति कारणे कार्यसम्भवः। अतः सूक्ष्मशरीरम् इत्याकारकमस्ति चेत् तत् स्थूलं वा भवेत् सूक्ष्मं वा भवेत्, स्थूलशरीरकस्य आरम्भकं निखिलमपि नष्टं, सूक्ष्मशरीरस्य आरम्भकं तु किञ्चित् वर्तते एव, तद्वर्तते, अतः एव एषः विरजापर्यन्तं गच्छति। तत्र यदा तरणं करोति तदानीं तस्यापि नाशो भवति इति उभयत्र गमनम् इत्याकारकमेव उभयत्र विनाशः इत्याकारकः यः अर्थविशेषः सः एकदृष्ट्या योग्यः एव खलु इति आक्षेप्तुः आशयः। किमर्थं योग्यः इति चेत् गतेः प्रयोजनवत्वं, गमनस्य प्रयोजनवत्वं तदानीमेव उपपादयितुं शक्यते इति युक्त्या आक्षेपं करोति। सूक्ष्मशरीरस्यापि आरम्भकं, यदि सूक्ष्मशरीरस्यापि आरम्भकं किञ्चित् कर्म नष्टं भवति तर्हि तत् सूक्ष्मशरीरमपि न तिष्ठति। न तिष्ठति चेत् एषः आत्मा कथं गच्छति मोक्षलोकपर्यन्तम्? अतः स्थितिरेव नोपपद्यते। स्थित्यनुपपत्तेः देवयानगतिः या प्रोक्ता अनेन देवयानेन पथा गच्छति इति, सा गतिः एव विरुद्धा भवति। अतः गतेरर्थवत्वं वक्तव्यं चेत् उभयथा एव, उभयत्रैव कर्मक्षयः इत्येव वक्तव्यम्। अन्यथा गतिश्रुतिः एव विरुध्यते, अन्यथा हि गतिश्रुतेः विरोधः इत्येवं रूपेण पुनः आक्षेपे प्राप्ते परिहरति। उपपन्नस्तल्लक्षणार्थोपलब्धेर्लोकवत्। पश्यन्तु, भगवन्तम् उपासीनानां देहवियोगकाले सर्वकर्मक्षयेऽपि उपपन्नो देवयानः पन्थाः। देहवियोगकाले सर्वेषां कर्मणां क्षये सत्यपि देवयानः पन्थाः उपपन्नो भवति। तदेव उक्तं खलु पूर्वं। गमनम् एतत् पथि मार्गे गमनं यद्वर्तते तत्कृते पूर्वयोग्यता एव सर्वकर्मक्षयः। किञ्चिदपि अवशिष्टं कर्म वर्तते तर्हि तत्कृते गेट् पास् एव न लभ्यते। एतन्मार्गे गन्तुमेव अर्हो न भवति। अतः एव एषः मार्गः देवयानमार्गः, अर्चिरादिमार्गः। अर्चिः नाम प्रकाशः, प्रकाशमार्गः। कर्म क्षयः नाभूत्, इतोपि कर्म वर्तते, पुण्यं वा पापं वा किमपि वा भवेत्, तदानीं तस्य कृते मार्गः एव अन्यो भवति, सः धूम्रमार्गः। अतः देवयानः पन्थाः एव सर्वकर्मक्षये एव भवति।
अतः तदानीमेव एषः मार्गः उपपन्नः। ये परं भगवदुपासनशीलाः ते एव एतस्य मार्गस्य कृते अधिकारिणः। भगवदुपासकाः एव, अन्योपासकाः उपासकाः एतन्मार्गस्य कृते अधिकारिणः न। कुतः? देवतान्तरोपासकाः फलान्तरं विचिन्त्यैव तदुपासनादिकं कुर्वन्ति, तत्फलादिकम् अधिगन्तुम् इच्छन्ति, तत्फलं तु तैः अनुभोक्तव्यमेव, अतः धूम्रमार्गेणैव गच्छन्ति, तदनुभवन्ति च। क्षीणे पुण्ये पुनः मर्त्यलोकं विशन्ति, पुनरपि यद्वर्तते तदीय अनाद्य विद्या संचित पुण्यपापादिकं तदाधारेण तत्र जन्यादिकं जननादिकं प्राप्नुवन्ति, अनुभवन्ति च। अतः चक्रवत् परिवर्तन्ते तेषाम्। एते तु देवयानपन्थाधिकारिणः। देवयानपन्थाधिकारिणः इति चेत् कर्म इत्याकारकम् ईषदपि न स्यात्। अतः सर्वकर्मक्षये एव एतत्र प्रवेशः। अतः स्पष्टयन्ति उपपन्नः कुतः? तल्लक्षणार्थोपलब्धेः। तल्लक्षणार्थः तल्लक्षणं यत् वर्तते तज्जातीयम् इत्यर्थः, तदेव लक्षणम् अस्य। अतः तज्जातीयं तज्जातीयार्थः अकर्मलभ्यार्थोपलब्धेः इत्यर्थः। नाम तज्जातीयार्थः इति चेत् कोऽर्थः? तदेव लक्षणम् एतस्य कृते। कर्म किञ्चिदपि न भवेत्, कर्मलभ्यार्थः एषः न। कः? परमपुरुषलोकः यो वर्तते, मोक्षलोकः। मोक्षलोकः अपि एकं फलं, परमपुरुष अवाप्तिः अपि एकं फलं, तदेव ब्रह्मप्राप्तिः इत्युच्यते। ब्रह्मप्राप्तिः यद्वर्तते तत्कृते कर्म वर्तते चेत् प्राप्तं न भवति। अतः स च अकर्मलभ्यार्थः। कर्मणा लभ्यः अर्थः अन्यः। कर्मणा लभ्यः अर्थः एषः परमपुरुषलोकावाप्तिः न। अकर्मलभ्यः एषः, कर्मलभ्यः न। अतः अकर्मलभ्यार्थः। तदानीमेव अकर्मलभ्यार्थः यो वर्तते तस्य उपलब्धिर्भवति। अकर्मलभ्यार्थः कः? ब्रह्मप्राप्तिः। तत्तादृशस्य फलस्य उपलब्धिः तदानीमेव भवति यदा सम्पूर्णरूपेण पुण्यपापक्षयः भवति। तदानीमेव एतस्मिन् मार्गे गन्तुम् अवकाशः, अन्यथा गमनमेव न सेत्स्यति। अतः तदानीमेव उपलभ्यते हि अकर्मलभ्यार्थः। केषां कृते? ब्रह्मोपासीनानां कृते एव अकर्मलभ्योऽर्थः भवति। अर्थः द्विविधः। अर्थो नाम प्रयोजनम्, अर्थः फलं, तद्विविधं। कर्मलभ्यम् अकर्मलभ्यम्। कर्मलभ्यं स्वर्गादिकं धूम्रमार्गेण गन्तव्यम्। अकर्मलभ्यम् एतत् मोक्षलोकः, एषः मोक्षलोकः। अतः परमपुरुषप्राप्तिः, ब्रह्मप्राप्तिः। अतः अयम् अकर्मलभ्यार्थः। तत् केषां कृते लभ्यते इति चेत् अकर्मलभ्यार्थः। अकर्मलभ्यार्थः ये परं ब्रह्मोपासनं कुर्वन्ति, परमपुरुषोपासनं कुर्वन्ति, भगवन्तमेव उपासनं कुर्वन्ति, नान्यं किमपि किञ्चिदपि। अतः सम्पूर्णं विश्वमपि ब्रह्मस्वरूपेणैव अनुसन्धानं करोति, ब्रह्म विना अन्यत् किमपि न। अतः ब्रह्मोपासीनानामेव अकर्मलभ्यार्थः। ब्रह्मोपासीनः एव स्वराट् भवति, विराट् भवति,
सस्वराट् भवति तस्य सर्वेषु लोकेषु कामचारो भवति सः यत्र कुत्रापि गन्तुमर्हति गच्छति चेदपि तत्कृते तु केवलं ब्रह्मोपासनमेव भवति नाम ब्रह्मदर्शनमेव भवति भवन्तं पश्यति चेदेव ब्रह्मदर्शनं स्वां स्वयं पश्यति चेदपि ब्रह्मदर्शनं तं पश्यति चेदपि ब्रह्मदर्शनं ब्रह्मान्तर्यामिणमेव अन्तर्यामिणं तं परमपुरुषमेव साक्षात्करोति अत एव अन्ततो गत्वा अहं मनुरभवं सूर्यश्च इत्येवं रूपेण एषः उपासकः अनुसन्धानार्हः भवति सस्वराट् भवति सर्वेषु लोकेषु कामचारी यस्मिन् कस्मिन्नोपि लोके सः कामानुगुणम् इच्छानुगुणं गन्तुमर्हति गच्छति चेदपि तल्लोकगत दोषः एतस्मिन् आरोपितं न भवति तत्स्पर्शः एव न भवति यतोहि ब्रह्मज्ञानी उनके ऊपर कुछ असर नहीं होगा ऐसा बोलते हैं ना एवं तस्य उपरि कोऽपि प्रभावः न भवति अतः सः कामचारः तस्य कृते यत्र कुत्रापि गमनादिकं शक्यं भवति लोकवत् कथमिति चेत् लोके एकं दृष्टान्तं दर्शयति लोके राजान् उपासीनानां प्राकृतपुरुष असाधारण अतिरमणीय अनेकार्थसिद्धिः राजानम् उपासीनः राज्ञः आश्रये विद्यमानाः ते राजभवने यत्र कुत्रापि गन्तुमर्हन्ति तेषां कृते सर्वत्रापि स्वातन्त्र्यं यतोहि राज्ञः अनुग्रहोऽस्ति परमपुरुषस्य अनुग्रहो वर्तते परमपुरुषं विना अन्यं कमपि एते न पश्यन्ति अतः एतेषां कृते सर्वेषु लोकेषु सर्वोऽपि लोकः भगवत्सृष्टः एव भगवल्लोकः एव भगवन्तं विना अन्यं कमपि यशः न पश्यति न द्रष्टुमपि अर्हति पश्यति चेदेव तस्यैव दर्शनं भवति अतः एतेषां कृते सर्वेषु लोकेषु कामचारो तद्वत् सर्वज्ञं सत्यसङ्कल्पं महोदारं महा उदारशालिनं तं परमपुरुषं परं ब्रह्म उपासीनाः ये वर्तन्ते तत्तादृशानाम् उपासीनानां कृते मोक्षाधिकारिणां कृते ब्रह्मज्ञानिनां कृते तु सर्वम् उपपन्नम् अतः तेषां कृते तु कोऽपि क्लेशः नास्ति अतः एते तत्तल्लोकादिकं गच्छन्ति चेदपि तत्तल्लोकगत दोषाणां प्रभावः एतेषाम् उपरि सर्वथा न भवति एते आकृष्टाः अपि न भवन्ति परं ब्रह्मोपासानि उपासीनानां देहपातसमये सर्वकर्मक्षयात् सर्वं कर्म क्षीणमभूत् नष्टमभूत् सर्वकर्मणामेव हानिः अतः देहपातादूर्ध्वम् अनुभोक्तव्यं किमपि फलमेव नास्ति कर्मफल अनुभवः एव न विद्यते कर्मफलानुभवः एव न विद्यते अतः न विद्यते इत्येतत् न विद्यते इति तु उपपादयितुं शक्यते परन्तु न विद्यते इति तु वक्तुं न शक्यते खलु यतोहि ब्रह्मज्ञानिनः वसिष्ठादयः ऋषयः तेपि अत्र तत्र अन्यत्र सर्वत्रापि आगच्छन्त्येव सञ्चरणादिकं कुर्वन्त्येव अतः सर्वकर्मानुफलानुभवः नास्ति इति वक्तुं न शक्यते अन्यकर्मादिफलादिकं तु अस्त्येव वसिष्ठादीनां कृते अन्यथा वसिष्ठविश्वामित्रवालखिल्यादयः गौतमादयः एते न ब्रह्मज्ञानिनः इति वक्तव्यं यदि ब्रह्मज्ञानिनः इति उच्यते तर्हि ते किमर्थम् अत्र तत्र अन्यत्रापि सञ्चरणादिकं कुर्वन्ति अत्र तत्र सर्वत्रापि भवन्ति अन्यथा ते ऋषयः न इति वक्तव्यं साक्षात्कृतपरमपुरुषस्वरूपाः इति न इति वक्तव्यं यदि साक्षात्कृतपरमपुरुषाः एते वसिष्ठादयः तर्हि एतेषां तु
पुनः अन्यत्र तत्र अन्यत्र सर्वत्रापि आगमनं पुनः कर्मानुगुण्येन जीवनम् इत्यादिकं किमर्थं कथं सम्भवति इति कदाचित् पुनः आक्षेपः स्यात्। अतः वदति वसिष्ठादीनां ज्ञानिनामपि कर्मफलरूपदेह अनन्तदेहान्तरसंयोगः भवति। पुत्रजन्मविपत्त्यादिषु सुखदुःखानुभवोऽपि दृश्यते। पुत्रजन्मादिकं भवति, विपत्तादिकं भवति, विपत्त्यादिकं भवति। ऋषयः एते पत्नीग्रहणादिकमपि कुर्वन्ति, एतेषां कृते दुःखादिकमपि भवति, तत्परिहारोऽपि भवति। विश्वामित्रः तत्कृते यज्ञादिसन्दर्भे दुःखादिकमभूत्। तदानीं श्रीरामचन्द्रः आहूतः, सः तदानीं तदीयविपत्त्यादिकं सर्वमपि पूर्णरूपेण दूरीकृतवान्। तद्दूरीकरणार्थं तत्कृते श्रीरामचन्द्रस्य कृते एषः विश्वामित्रः बलातिबलादि मन्त्रादीनाम् उपदेशादिकमपि अकरोत्। एतद्व्याजेन सन्तुष्टः सन् विपत्तिस्तु आसीत् खलु, तद्विपत्तिपरिहारार्थं श्रीरामचन्द्रः आगतः खलु, तर्हि विश्वामित्रः किं ब्रह्मज्ञानी उत न? यदि ब्रह्मज्ञानी तत्कृते तत्र विपत्त्यादिकमेव नागच्छेत्, आयाति। अतः ब्रह्मज्ञानी भवति चेदपि मध्ये मध्ये तेषां कृतेपि कर्मादिकं शिष्टम्, अतः एव विपत्त्यादिकम् आयाति, तत्परिहारादिकमपि भवति। अन्ततो गत्वा विरजानदीतरणं यदा भवति तदानीं तु सर्वं विनष्टं भवति। अतः कर्मक्षयः इत्याकारकः उभयत्रैव चिन्तनीयम्। एकत्र चिन्त्यते चेत् वसिष्ठादीनां ऋषीणां विषये विरुद्धार्थकल्पनं भवति इत्यपि पुनः सन्देहः स्यात्। अतः ताम् आशङ्काम् उद्भाव्य परिहरति इत्याशङ्क्य आह। एते वसिष्ठादयः ऋषयः, विश्वामित्रादयः ऋषयः, एते पुनः पुनः आयान्ति। यावत् अधिकारं ते आयान्ति। एते यद्यपि मुक्ताः एव, साक्षात्कृतपरमपुरुषस्वरूपाः एव, सद्विद्यासम्पन्नाः एव, अधिकृत अधिकारिणः एव, परन्तु परमपुरुषः एतेषां कृते किमपि अधिकारादिकं यच्छति। तत्र गत्वा एतादृश अधिकारमवाप्य एतत् कार्यं परिपूर्य आगच्छ इति। तदानीं ते आगत्य तत् अधिकृत अधिकारपर्यन्तमेव तेषां कृते तत्सम्बन्धादिकं भवति। देहपातानन्तरम् अर्चिरादिका गतिः प्राप्ता। साक्षात्कृत परमपुरुषधर्माणः एव एते। देहपातादूर्ध्वं तरितव्यकर्मफलभोगाभावात् देहपातसमये एव कर्मक्षयः। वसिष्ठादीनां तु आधिकारिकाणां तेषां कृते कश्चन अधिकारः वर्तते, एतत् कार्यं भवता निर्वोढव्यम् इति। अधिकारसमाप्ति तेषां कृते अर्चिरादिगतिर्नास्ति। तेषाम् अधिकारः वर्तते खलु, स च अधिकारः पूर्णः भवेत्, तावत्पर्यन्तं तेषां कृते अर्चिरादिगतिरेव नास्ति। अतः एते ऋषयः साक्षात्कृतधर्माणः वसिष्ठादयः, वालखिल्यादयः, विश्वामित्रादयः स्वकीयं कार्यं परिपूर्णरूपेण निर्वर्त्य एव एते अर्चिरादिगमनार्थम् अधिकारिणः भवन्ति। अन्यथा एतेषां कृते अर्चिरादिगमनाधिकारः एव नास्ति। अतः यावदधिकारं एते अत्र तिष्ठन्ति स्वकीयं कार्यं पूर्णरूपेण कुर्वन्ति। अपि तु अधिकारे अवस्थितिरेव अधिकारहेतुभूतकर्मणः फलदानाय आरब्धत्वात्। अधिकारहेतुभूतं यत् कर्म वर्तते तत् फलदानार्थम् आरब्धम्। अतः आरब्धं कर्म तु यावत्पर्यन्तं भुक्तं न भवति तावत्पर्यन्तं पूर्णं न भवति। अतः आरब्धकर्म नाशपर्यन्तमपि एते अत्र भवति, यद्यपि साक्षात्कृतधर्माणः। केचन
योगिनः भवन्ति। एते योगिनः एतान् पश्यामः चेदेव ज्ञायते। एतेषां वृत्तिः, चरित्रं, दर्शनं, गमनम्, आगमनं सर्वं पश्यामः चेत् एते सर्वथा ब्रह्मज्ञानिनः संपूर्णरूपेण साक्षात्कृत परमपुरुषधर्माणः इत्येवं रूपेण स्पष्टरूपेण उपपादयितुं शक्यते। तथापि एते अत्र भवति इति चेत् किमपि प्रारब्धं कर्मादिकं वर्तते तत् अनुभोक्तव्यं, तदर्थमेव अत्र तिष्ठन्ति। यदा च देहपातः भवति तदानीं तु एतेषां कृते मुक्तिरेव। परन्तु एते वसिष्ठादयः एतेषां कृते कश्चन अधिकारः अस्ति। स च अधिकारः परिपूर्णः भवेत्। तावत्पर्यन्तं साक्षात्कृत ब्रह्मस्वरूपाः अपि इमे अत्रैव भवन्ति। यद् फलदानाय आरब्धत्वात् अधिकारे एव अवस्थितिः, अतः वारं वारम् आगत्य तत्कार्यं परिपूरयन्ति। यदा च प्रारब्धं फलं दातुं तत्तादृशं कर्म परिपूर्णं भवति तदानीमेव एतेषां कृते अर्चिरादिगतिः। तावत्पर्यन्तम् अधिकारसमाप्तिपर्यन्तं तु एतेषां कृते अत्रैव अवस्थानं, नाम एतादृशसन्दर्भे एव एते भवन्ति। अतः अधिकारे अवस्थितिरेव एतेषाम् अधिकारहेतुभूतकर्मणः फलदानाय आरब्धत्वात् यद्यपि ज्ञानिनः, परन्तु आरब्धं हि कर्म फलानुभवेनैव क्षीयते। यतोहि फलं दातुम् आरब्धं कर्म तत् फलानुभवेनैव क्षीयते। अतः अनुभवपर्यन्तं तु एते अत्रैव तिष्ठन्ति। अतः एतेषां वसिष्ठादीनां कृते यावदधिकारम् अवस्थितिः, अधिकारपरिसमाप्तिपर्यन्तम् अत्रैव अवस्थितिः। यदा च अर्चिरादिमार्गेण गच्छन्ति तदानीं सम्पूर्णरूपेण विधमनमेव कर्मक्षयः एव अत्रैव। तदनन्तरमेव अर्चिरादिमार्गेण गमनं, विरजातरणं, परमपुरुषलोकावाप्तिः इत्यर्थः। कर्मसम्बन्धः भवति इति वा? कर्म प्रारब्धकर्मसम्बन्धः वर्तते इत्यर्थः। फलदानार्थम् आरब्धमस्ति खलु, अतः ऋषीणामपेक्षयापि एते मुक्तात्मानः श्रेष्ठाः। अतः ऋषयः अपि एतान् आदरेण पश्यन्ति। अत एव सप्तऋषिमण्डले विद्यमानाः अपि ऋषयः एनं स्वागतादिकं कुर्वन्तः, अर्चयन्तः एनं प्रेषयन्ति, अग्रे सारयन्ति। अतः यावदधिकारसमाप्तिः तेषाम् अवस्थानमेव इत्यर्थः इति। वयं तु केवलम् एतत् प्राकृतदेहसम्बन्धस्य आधारेण आलोकयामः। तदानीं तु मुक्तात्मापेक्षया तु ते एव ज्येष्ठाः खलु इत्येवं रूपेण। मुक्तात्मा तु सर्वेषाम् अपेक्षया श्रेष्ठः एव, यतोहि परमपुरुषलोकाधिकारी सः। अतः इत्यर्थः इति साम्परायाधिकरणम्। साम्पराये कर्तव्याभावात् तथा ह्यन्ये छन्दत उभया विरोधात् गतेरर्थवत्वमुभयथान्यथा हि विरोधः उपपन्नस्तल्लक्षणार्थोपलब्धेर्लोकवत् यावदधिकारमवस्थितिराधिकारिकाणाम् इति पंचसूत्रात्मकम् इदं साम्परायाधिकरणं सम्पूर्णम्। तदग्रे अनियमाधिकरणम्। श्रीमते रामानुजाय नमः। अच्छा, इदं तु एकादशम् अधिकरणं न, 12 अधिकरणं साम्परायाधिकरणम्। अग्रे तु अनियमाधिकरणं यद्वर्तते तत् 13 अधिकरणं, 13तमम् अधिकरणम् इत्यपि वक्तुं शक्यते। श्रीमते रामानुजाय।